परमजीशक्त्याः 2000 मई मासः सफलः भवतु। एतदर्थं मासिकं परम निवेदनं। पप्रवा 108। परमं शरणं गच्छामि, हंसं शरणं गच्छामि, अद्वैतं शरणं गच्छामि, आनंदम शरणं गच्छामि, चरणम शरणं गच्छामि। हे परम जी, मुझ पर कृपा करो। सिर झुकाकर परम जी को नमस्कार करती हूँ। अस्मिन् परम निवेदने स्वां दिव्य शक्तिं ददातु। मई मासः मम कृते एतत् परम निवेदनं कुर्वतां कृते तथा पितृवाय कृते लाभदायकः भवतु। अस्मिन् मासे मम व्यापार व्यवसाये कृषौ पशुपालने कार्यां च अधिकां सफलां ददातु। मम देशः अधिकः समृद्धः भवतु। धनम् अधिकम् आगच्छतु। व्ययः न्यूनः भवतु तथा कुरुत्। धनस्य यथोचितः उपयोगः भवतु। पितृवाय प्रचारार्थम् अपि व्ययं करिष्यामि। ऋणात् मुक्तिं ददातु। धने प्रगत्यां व्यवसायोन्नत्यां च सपयति। परमजी समक्षं तथा डॉक्टर जीत समक्षं नम्रः भविष्यामि। पितृवाय कृते समयं दास्यामि। चार्टर्ड अकाउण्टायः मम लाभे सन्तु। गुरुवासरे आयवृद्धि पितृवाय कक्षाम् उपस्थास्यामि। मम भौतिक विकासः शीघ्रं भवतु। मम लक्ष्याणि सिद्धानि भवन्तु। मम अवरुद्धं कार्यं शीघ्रं सिद्धं करोतु। अस्मिन् मासे अहं यत् पप्र करिष्यामि, अन्यान् अपि करिष्यामि, तासां सर्वासाम् इच्छानां पूर्तिः भवतु। मम यशः वर्धताम्। अहम् उत्तम पितृवाय प्रचारकः भवितुम् इच्छामि तथा परमजी जीवान् अन्वेषयिष्यामि। प्रतिदिनम् एकस्मै व्यक्तये गुड्लक पप्र कार्ड अथवा पितृवाय नोटबुकं प्रशिक्षणेन सह अर्पयिष्यामि। मम प्रचारकार्यस्य विवरणं डॉक्टर अजितये प्रति बुधवासरे मम मासस्य अन्तिमे बुधवासरे दास्यामि। कृषकान् वदामि, पितृवाय शक्त्याः अधिका फसलः भविष्यति। पशुषु दुग्धवृद्धि, गुणवृद्धि च भविष्यति। महान् लाभः भविष्यति। मम वीरतां ददातु। अपरिचितेषु जनेषु पितृवाय प्रचारस्य साहसं वर्धताम्। पितृवाय रक्षां करिष्यामि। चोरान्, दुष्टान् तथा निन्दकान् कक्षात् दूरं स्थापयिष्यामि। अहं प्रामाणिकः, आज्ञाकारी, वीरः पितृवाय कर्ता अस्मि। अन्यान् अपि तथैव करिष्यामि। मई मासे ग्रीष्मऋतौ शरीरं मनः च अधिकं स्वस्थं भवतु। रोगप्रतिरोधक शक्तिः वर्धताम्। निर्जलीकरणं, वमनप्रवाहिका, आम्लपित्तं, सूर्यतापदाह, दुर्बलता, त्वचारोगाः, अन्ये रोगाः च न भवन्तु। यदि रोगः आगच्छेत् तर्हि पप्रजलस्य प्रभावेन शीघ्रं निर्वर्तताम्। मासस्य अन्तमे रविवासरे रोगनिवारणकक्षाम् उपस्थास्यामि। मम मनः मम कृते पितृवाय कृते च सुखदायकं भवतु। प्रतिदिनं परमयोगं करिष्यामि। त्रिवारं नित्यपरमयोगः तथा त्रिवारं वा अधिकं विशेषपरमयोगः। सद्बुद्धिवर्धताम्। सम्यक् शीघ्रं निर्णयं गृह्याम्। अग्रे गच्छेयम्। मनसि स्थिता दोषाः नश्यन्तु। परमध्यानकाले दिव्यानुभवः भवतु। शक्तिः, स्फूर्तिः, उत्साहः च सदा वर्तताम्। अल्पे काले अधिकं कार्यं करिष्यामि। जनहितार्थ पितृवाय जनकार्यः अपि करिष्यामि। शुक्रवासरे पितृवाय इंटरनेशनल क्लब सभा, परमजी वचनपाठ, परमजी ध्यान कक्षा च उपस्थास्यामि। जनान् वदामि, शुक्रवासर कक्षायां रोगनिवारणसत्रं भविष्यति, येन सर्वेषां रोगेषु राहितः भविष्यति। मई मासे पितृवाय प्रचारस्य युक्तिं, बुद्धिं, शक्तिं च ददातु। डॉक्टर अजितस्य ऑनलाइन पितृवाय कक्षा यूट्यूब P3Y THF DR अजित मध्ये तथा दैनिक साप्ताहिक पितृवाय कक्षा P3Y THF 7 AM 7 PM अन्येषु शाखा चैनलेषु च निरन्तरम् उपस्थास्यामि। P3Y THFस्य देशे विदेशे च अनेकाः यूट्यूब शाखा चैनलाः सन्ति। देशे विदेशे च दुःखितान् जनान् गुड्लक पप्र कार्ड दास्यामि। पप्र तथा परमयोगं शिक्षयिष्यामि। तेषां नाम, दूरभाष संख्या, क्षेत्रम् इत्यादि P3Y THF गूगल फॉर्म मध्ये लिखितास्यामि। P3Y प्रेरक गुरुः भविष्यामि। P3Y त्रयः महान् सूत्रा। 1. सत्यं।
पितृव्यशक्त्याः कार्यं सिद्धं भवति। विश्वे कदापि अपि गली नास्ति यत्र पितृव्यशक्तयः न प्रवृत्ता। 2. पात्रता, प्रामाणिकता, आज्ञाकारिता, वीरता। सदा हसन्तु, अन्यान् अपि हसयन्तु। पितृव्य कक्षा उपस्थित्याम् उमरगाम यात्रा क्रियताम्। 3. जयघोष, विना प्रचार नहीं उद्धार। प्रचारं विना उद्धारः न भवति। मम परिवारे सुख शान्ति च वर्तताम्। मम व्यर्थः क्रोधः न आगच्छेत्। बालका अग्रे गच्छन्तु, सद्गुणवन्त भवन्तु, तेषां सम्यक् मार्गदर्शनं भवतु, उत्तमा संगति लभ्यताम्, अध्ययने स्मरणशक्तिः वर्धताम्, मम कृते सद्बुद्धिः भवतु। बालकान् पितृव्य 16 संस्कारान् दास्यामि, सत्यं शिक्षयिष्यामि। बालकान् प्रति कुशलविद्यार्थी परं निवेदनं प्रतिदिनं पाठयिष्यामि तथा परं विद्यामन्त्रदीक्षां दास्यामि। गृहे धनवृद्धिः भवतु, तदर्थः परं लक्ष्मीमन्त्रं दीक्षाम् अपि स्वीकरिष्यामि। पितृव्य गर्भगीता पठयिष्यामि। पितृभ्यः शान्तिं ददातु। पितृदोष, वास्तुदोष, सर्वे दोषाः च दूरं भवन्तु। पनोति, ग्रहदोषाः, शत्रो, दुष्टदृष्टि, दूषिता संगति, उपरि वातः, भूतप्रेताः, आर्थिककष्टानि, आकस्मिक दुर्घटनाः, अग्नि, भूकंप, आंधी, तूफानः, प्राकृतिक आपदाः, तापघात, नकारात्मक विचाराः इत्यादिभ्यः मम तथा मम परिवारस्य रक्षां करोतु। विकटपरिस्थितिः न आगच्छेत्। यदि आगच्छेत् तर्हि पितृव्यशक्त्याः अहं तां तरयिष्यामि। अधिकां पितृव्यशक्तिम् इच्छन् कट्टर पितृव्यकर्ता परमजी आज्ञाः उमरगाम पीडीएमी यात्रां करिष्यति। उमरगाम पीडीएमी यात्रा कक्षायाः उपस्थित्या पितृदोषनिवारणं भवतु। परमजी उमरगामं तीर्थस्थलं, पीडीएमी स्थलं, कुम्भस्थलं च कृतवन्तः। एतां यात्रां कृत्वा मनसि अद्भुतशान्तिः, शीघ्रम् इच्छापूर्तिः तथा पितृव्य कुम्भशक्त्यै लाभः भवति। अन्यां यात्रां कृत्वा अनन्तरम् उमरगाम यात्रा अधिक फलदायिनी भवति। उमरगाम पीडीएमी यात्रा पितृव्य कक्षा 2026 मई 17 रविवासरे प्रातः 9:30 भविष्यति। ततः अनन्तरं डॉक्टर अजितेन रोगनिवारण हीलिंग पावर सेशनं भविष्यति। भवन्तः अपि एकं रोगिणं सूचयन्तु, तस्य कष्टे राहितः भविष्यति। यः आगच्छति सः लभते। उमरगाम स्थिते पीडीएमी केन्द्रे आगमनाय ऑनलाइन RSVP गूगल द्वारा P3Y THF RSVP इति करिष्यामि तथा मोबाइल नंबर +91 88 499 69887 इति अस्य मे अपि सूचनां दास्यामि। ऑनलाइन RSVP कर्तुं सहायस्य रेखां संख्या +91 79904 49894। अस्मिन् मये मासे अवकाशदिनेषु उमरग्रामे वेकेशन् परमयोग शिबिरं भविष्यति। मई 13 तः मई 16 पर्यन्तम्। सूरतनगरात् उमरग्रामं प्रति पीडीएमी P3Y प्रचारपदयात्रा मई 10 तः मई 16 पर्यन्तं। मध्ये नवसारी, अमलसाड, वलसाड, वापी, दमन इत्यादि स्थानानि आगमिष्यन्ति। मार्गमध्येषु ग्रामेषु P3Y प्रचारः तथा कक्षां भविष्यन्ति। मई 12 दिनाङ्के सायं 4:30 ग्रामे कछोली अमलसाडे डॉक्टर अजितस्य परमयोग कक्षा तथा हीलिंग पावर सेशनं भविष्यति। मई 16 दिनाङ्के पदयात्रिभिः सह पीडीएमी स्थानानां दर्शनम् अपि भविष्यति। P3Y कैलेण्डरे लिखितानि सर्वाणि उत्सवानि कक्षातः प्रेमणः उत्साहेन च आचरयिष्यामि। मासिकः शिवरात्रि मई 15, अमावस्या रुकावट निवारण P3Y कक्षा मई 16। मई मासस्य प्रारब्धं हे परमजी भवते समर्पयामि। मम प्रारब्धं शुभं कुरुत।
अहम् अस्य मासिकपरमनिवेदनस्य प्रचारम् एकस्मिन् वा अधिकेषु व्यक्तिषु करिष्यामि। अस्मिन् मासे सत्कर्माणि करिष्यामि। पितृव्यै कृत्वा सेवां करिष्यामि। तेषां प्रति आदरभावं धारयिष्यामि। पितृव्यै केन्द्रं स्वच्छं रक्षयिष्यामि। परमजी आदेशां स्थितः भविष्यामि। माम् अधिकं सुखिनं, समृद्धं, शान्तं, स्वस्थं, निरोगम्, आनन्दमयं, शक्तिशालिनं, वीरं च कुरुत। पितृव्यै शक्त्याः मम मई मासः अति उत्तमः भवतु। आवश्यकतानुसारं रोगे सङ्कटे वा मार्गदर्शनार्थ डॉक्टर अजितस्य मोबाइल नंबर +91 9898 772036 सम्पर्कं करिष्यामि। दूरवाणी अग्रे प्रेषयिष्यामि तथा तस्य आज्ञानां स्थितो भविष्यामि। डॉक्टर अजितं प्रति प्रश्नान् पृच्छन्तु। डॉक्टर अजित एंड योर क्वेश्चन इति टेलिग्राम समूहे योजयिष्यामि। डॉक्टर अजितः समस्याः समाधायकः अस्ति। सर्वासां समस्याणां समाधानं पितृव्यै शक्त्याः सम्भवति यदि जनः वचनं गृह्णाति। पप्रभादस् इच्छापूर्णा सति अहं परमात्मने धनराशिं यया मुद्राम् अहम् अर्जयामि तां राशिं स्वयं निश्चयतः दास्यामि। अथवा 1 लीटर जलं वा 1 पुष्पं परमात्मने अर्पयिष्यामि। पप्रभा 11 इच्छापूर्णा सति अहम् एक नूतनं व्यक्तिं गुड्लक पप्र कार्ड दास्यामि। एक ऑनलाइन पितृव्यै कक्षाम् उपस्थास्यामि। पितृव्यै वेबसाइट pitrvythf.com अवलोकयिष्यामि। मम पितृव्यै अनुभवम् 1-2 मिनिट दीर्घं गुरुवासरे वाट्सएप द्वारा प्रेषयिष्यामि। अहं पितृव्यै परमज्ञानपत्रिका तृतीयवर्षस्य 4th अङ्कं सर्वगृहं मङ्गापयिष्यामि तथा वार्षिकः सदस्यत्वं स्वीकरिष्यामि। एतत् मासिकपरमनिवेदनं तथा तस्य फलं हे परमजी तुभ्यं समर्पयामि।